गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती दीनामवित्र्यावतु गुरवे सर्वलोकानां विशदे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। अथ आयुष्य सूक्तम्। ॐ यो ब्रह्मा ब्रह्मण उज्जहार प्राणैः शिरः कृत्तिवासाः पिनाकी ईशानो देवः स न आयुर्दधातु तस्मै जुहोमि हविषा घृतेन बिभ्राजमानः शरीरस्य मध्याद्रोचमानो घर्मरुचिर्य आगात् समृत्युपाशानपनुत्य घोरानिहायुषेमो घृतवत्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्नीषु गर्भं यमाददात् पुरुरूपं जयन्तम् सुवर्णरम्भग्रहमर्कमर्चं तमायुषे वर्धयामो घृतेन श्रियं लक्ष्मीमौफलामम्बिकां गां षष्ठीं च यामिन्द्रसेनेऽद्युदाहुः तां विद्यां ब्रह्मयोनिगुं स्वरूपामिहायुषे तर्पयामो घृतेन दाक्षायण्यः सर्वयोन्यः स योन्यः सहस्रशो विश्वरूपा विरूपाः ससूनवः सपतयः सयोध्या आयुषेनो घृतमिदं जुषन्ताम् दिव्यागणा बहुरूपाः पुराणा आयुष्टिदो नः प्रमथ्नन्तु वीरान् तेभ्यो जुहोमि बहुधा घृतेन मानः प्रजागुम्रीरिषो मोत वीरान् एकः पुरस्तात्यलिदं बभूव यतो बभूव भुवनस्य गोपाः यमप्येति भुवनगुंसां पराये सनो हविर्कृतमिहायुषे एतु देवः वसून् रुद्रानादित्यान् मरुतोदसाध्यान् भृभून् यक्षान् गन्धर्वागुश्च पितृगुश्च विश्वान् भृगून् सर्पागुश्चाङ्गिरसोद सर्वान् कृतगुं हुत्वा स्वायुष्यामहयामशिश्वतो विष्णो त्वं नो अन्तमश्चर्मयश्च सहन्त्या प्रतेधारा मधुश्च्युत उत्सं दुःप्रते अक्षितम् ॐ शान्तिः शान्तिः शान्तिः।